प्रतिपादितं विद्यते। तत्सर्वं अधुनापि प्रासंगिकं विद्यते। अधुना वैज्ञानिकाः अपि यत् प्रयोगशालादिषु विवेचनं कुर्वन्ति वैज्ञानिकानां पदार्थानां परिष्करणे निर्माणे वा, तत्सर्वं साधर्म्यवैधर्म्यविवेचनमुखेनैव कस्यापि पदार्थस्य यदि तत्त्वज्ञानम् अपेक्षितम् अस्ति विज्ञानदृष्ट्या, समाजदृष्ट्या, व्यवहारदृष्ट्या, तर्हि तत्र पदार्थे के के समानाः धर्माः सन्ति इति सूक्ष्मदृष्ट्या विज्ञेयः। यदि पदार्थेषु, समाजे विद्यमानेषु मानवेषु साम्यं ज्ञातं चेत् किं तेषां पारस्परिकं वैषम्यं, तद्वैषम्यं ज्ञातं चेत् वस्तुतः तस्य समाजस्य, तस्य तत्त्वस्य, तस्य पदार्थस्य तात्विकं ज्ञानं भवति। तेषां समानधर्माणां विरुद्धानां धर्माणां परिज्ञानेन इदं तत्त्वज्ञानं व्यवहारे अपि उपयोगी भवति, वैज्ञानिके आविष्करणे अपि अत्यन्तम् उपयोगी भवति, अथ च अस्माकं शास्त्राणां पदार्थानुशीलने अपि महत्त्वपूर्णां भूमिकाम् आदधात्येव। अतः येयं परमाणुचर्चा, परमाणुपरिमाणचर्चा विद्यते सा वस्तुतः आधुनिकविज्ञानदृष्ट्यापि अत्यन्तम् उपयोगिनी विद्यते। यदि शास्त्रे अत्यन्तं सूक्ष्माणां विचित्राणां पदार्थानां साधर्म्यवैधर्म्यज्ञानम् अस्माभिः कर्तुं शक्यते तर्हि इमे शास्त्रमर्मवेत्तारः समाजे वैज्ञानिकक्षेत्रे अपि साधर्म्यवैधर्म्यविवेचनमुखेन तात्विकं ज्ञानं कर्तुं प्रभवन्त्येव। तेन तात्विकेन ज्ञानेन समाजम् उपकर्तुं, समाजम् अग्रेसर्तुं, वैज्ञानिकानां तत्त्वानाम् अन्वेषणं वा अहमहमिकया विधातुं सक्षमाः समर्थाः भविष्यन्ति। अतः अहं भवतः सर्वान् सप्रश्रयं निवेदये यत् एतेषां शास्त्राणां सूक्ष्मानुशीलनमाध्यमेन वैज्ञानिकपर्यालोचनेपि कश्चन प्रयासः नूनम् आस्थेयः इति। परमाणुपरिमाणकारणतायाः सूक्ष्मं विवेचनं भवद्भिः सर्वैः अवगतम्। पारिमाण्डल्यशब्दः कथं परमाणुपरिमाणवाचकः, पारिमाण्डल्यम् अणुपरिमाणम् इति कथं सिद्धं भवति, परिमण्डलशब्दार्थः कथं परमाणुः, सादृश्ये साधर्म्ये के भेदाः सन्ति पारस्परिकाः, कारणत्वं चान्यत्रपारिमाण्डल्यादिभ्यः, तर्हि अत्र आदिपदेन केषां केषां तत्त्वानां परं महत्त्वादिपरिमाणादीनां सङ्ग्रहः भवतीति भवद्भिः सर्वम् अवगतम्। अन्ते अहं भवतः सर्वान् धन्यवादशतैः सभाज्य विरमामि। धन्यवादः।